व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरनिशविप्लावयन्माम् आविर्भूयाद्धनग्महिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि सहृदयाः सज्जनाः जिज्ञासवः छात्राः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते। एतस्मिन् महाभाष्यव्याख्याने आकडारादेका संज्ञा इति सूत्रस्य व्याख्यानं साम्प्रतं प्रचलति। तत्र पक्षद्वयं तत्र विकल्पितं भगवता भाष्यकारेण आकडारादेका संज्ञा इति सूत्रस्य एकः पक्षः आकडारादेका संज्ञा इत्येवं रूपं सूत्रस्य, अपरः पक्षः प्राकाडारात् परं कार्यम् इति सूत्रस्वरूपस्य। उभयोः अपि विवेचनं सञ्जातम्। अनन्तरं भगवता भाष्यकारेण आकडारादेका संज्ञा इति सूत्रस्वरूपस्य यानि यानि प्रयोजनानि मुख्यानि सन्ति तानि अपि तत्पक्षे दर्शितानि। एतेषु प्रयोजनेषु सत्सु आकडारादेका संज्ञा इति सूत्रस्य स्वरूपं स्वीकरणीयम् इति सिद्धं भवति। अनन्तरं भाष्यकारः कथयति काश्चन एवं भूताः संज्ञाः यत्र तासां क्वचित् संज्ञाद्वयोः संज्ञात्रयस्य वा संज्ञाद्वयस्य संज्ञात्रयस्य वा समावेशः दृश्यते इति विषये पूर्वं प्रातिपदिक संज्ञा कथिता। अर्थवत् प्रातिपदिकम् अर्थार्थवत् शब्दस्वरूपं प्रातिपदिक संज्ञा भवति। अनन्तरं गुणवचनं च इत्युक्तम्। अर्थात् गुणवचन संज्ञं च भवति अर्थवत्। अत्र एक विषयत्वात् च अत्र गुणवचनं च इत्यत्र चकारकरणात् गुणवचन प्रातिपदिक संज्ञयोः समावेशः दृश्यते। तत्र उत्तरासु च संज्ञासु प्रातिपदिकम् इत्यस्य अनुवर्तनं भवति। तो ताभिः सह प्रातिपदिक संज्ञा अपि समावेशः भवति। गुणवचन संज्ञा तु ताभिर्बाध्यते। अतः तत्र गुणवचनवाचिनः ये शब्दाः सन्ति तेभ्यः शय प्रत्ययः भवति, किन्तु समास संज्ञया संज्ञकः यः शब्दः सः गुणवाचकः न भवति इति कृत्वा ब्राह्मणादि इत्यस्य तत्र कथनं वर्तते। तदेव गुणवचन ब्राह्मणादिषु ब्राह्मणादिभ्यः शय इति सूत्रं वर्तते शयकरणाय। एवमेव प्राणभिज्जाति लक्षण प्रत्ययवादनार्थं अत्र युवाद्यण समावेशार्थं च तत्र अत्र ब्राह्मणग्रहणं कृतं वर्तते इति गुणवचनं च इति वार्तिक विषये एतादृशं व्याख्यानं सञ्जातम्। एवमेव प्रातिपदिक संज्ञया सह तत्र समास संज्ञायाः कृत संज्ञायाः तद्धित संज्ञायाः अव्यय संज्ञा सर्वनाम संज्ञायाः एवं तत्र सर्वलिंगा जाति संज्ञायाः एतस्य तत्र तात्पर्यं तत्र समावेशः भवति इति प्रतिपादितम्। एवं संख्या संज्ञा
संख्या संज्ञा विधायकं सूत्रं वर्तते बहुगण वट इति संख्या तत्र यत् प्रातिपदिक संज्ञा वर्तते तया सह संख्या संज्ञा अपि समावेशः यथा बहुशब्दः वर्तते बहुशब्दः नित्यं बहुवचनान्ता तस्यापि बहवः बहून् बहुभिः बहुभ्यः बहुभ्यः बहूनां बहुषु एवं रूपं चलति एतस्य प्रातिपदिक संज्ञा अपि भवति संख्या संज्ञा अपि भवति एवमेव गणशब्दः बहुगण डति डति प्रत्ययान्त शब्दः यथा कति शब्दः वर्तते तस्य प्रातिपदिक संज्ञा अपि भवति संख्या संज्ञा अपि भवति इत्थं प्रातिपदिक संज्ञया सह संख्या संज्ञायाः अपि समावेशः भवति अग्रे वार्तिकं वर्तते डू च डू संज्ञा च वक्तव्या अत्र प्रश्नः भवति डू इत्यनेन कस्य ग्रहणं डू इत्यनेन कस्य ग्रहणं स्यात् इति प्रश्नः भवति अत्र एतस्मिन् विषये भाष्यकारः स्वयमेव कथयति का पुनर्डू संज्ञा षट् संज्ञा अर्थात् षट् संज्ञायाः अपरं नाम डू इति भवति डू इति संज्ञा प्राचीनानां मतेन तत्र एषा संज्ञा स्वीकृता वर्तते प्राचीनैः सा संज्ञा अत्र दर्शिता वर्तते एवमेव अत्र किं भवति यस्य संख्या संज्ञा भवति प्रातिपदिकस्य तस्यैव षट् संज्ञा भवति श्रान्ता षट् डति च डत्यन्ता संख्या षट् संज्ञा स्यात् या डति प्रत्ययान्तः कति प्रभृति शब्दाः एवं भूताः ये सन्ति येषां बहुगुण विदुरति संख्या सूत्रेण पूर्वं संख्या संजाता तस्मात् पूर्वमपि तस्यैव डति प्रत्ययान्तस्य तत्र प्रातिपदिक संज्ञा वर्तते प्रातिपदिक संज्ञकस्य डति प्रत्ययान्तस्य अनन्तरं संख्या संज्ञा भवति बहुगुण संख्या इति सूत्रेण पश्चात् च डति च इति सूत्रेण तस्यैव षट् संज्ञा भवति एवम् एतासां संज्ञानां तत्र समावेशः भवति अर्थात् एतस्मिन् विषये आकडारादेका संज्ञा इति सूत्रसत्त्वापि तत्र वचनसामर्थ्यात् एताः संज्ञाः तस्य प्रातिपदिकस्य भवन्ति इति कथनं वर्तते एवं एक द्रव्योपसेवनी संज्ञाः तो एक द्रव्योपनिवेशनी संज्ञा एक द्रव्योपनिवेशनी इत्यस्य किं तात्पर्यम् एकं द्रव्यम् उपनिवेशनी एकं द्रव्य एकस्मिन् द्रव्ये याः उपनिविश्यन्ते ताः संज्ञा अर्थात एकस्यैव द्रव्यस्य वाचिका या संज्ञा एवं भूता संज्ञा सन्ति तासां तत्र समावेशः करणीयः तासां समासां समावेशः भवति तत्र प्रश्नः भवति एवं भूताः एक द्रव्योपसेविन्यः संज्ञाः काः सन्ति इति विषये अत्र यद्यपि कुत्रापि एतस्य विषये कथनं तथा नास्ति किन्तु एवं भूताः संज्ञाः याः एकस्यैव द्रव्यस्य बोधिका भवन्ति यथा सर्व इति शब्दः वर्तते विश्व इति शब्दः वर्तते यदा सर्वद्रव्योपनिवेशनित्वं तत्र भवति तदा तस्य सर्वनाम संज्ञा भवति इन सर्वो नाम कश्चित् तस्मै सर्वाय देहि विश्वः नाम कश्चित् तस्मिन् तस्मै विश्वाय देहि एवं रूपेण प्रयोगः भवति
तत्र सर्वसंज्ञा एक द्रव्योपसेविनी वर्तते। एवमेव विश्वसंज्ञा एक द्रव्योपसेविनी केवलम् एकस्य द्रव्यस्यैव वाचिका भवति। एवं भूतानां संज्ञानामपि समावेशः भवति। तात्पर्यम् इत्थं वर्तते। एक द्रव्योपसेविनी संज्ञा इत्येतच्च वक्तव्यं। किमर्थमिदमुच्यते? यथा न्यासे एव भूयिष्ठाः संज्ञाः क्रियन्ते। तत्र सूत्रानुसारमेव यथा प्रातिपदिक संज्ञा, गुणवचन संज्ञा, समासकृत तद्धिताभ्य सर्वनामा सर्वलिंगा जाति एवं भूताः संज्ञाः पूर्वं कथिताः सन्ति ताः सर्वापि संज्ञाः तत्र यथा न्यासेव अनेकाः संज्ञाः क्रियन्ते। भूयिष्ठाः इति कृत्वा अनेकाः संज्ञाः क्रियन्ते। अत्र एक द्रव्योपसेविनी संज्ञा इत्यस्यापि कथनस्य कः आशयः? किमर्थमिदम् उच्यते? उच्यते सन्ति च एव अत्र काश्चित् अपूर्वाः संज्ञाः वर्तन्ते। अपि च एतेन आनुपूर्वेण सन्निविष्टानां बाधनं यथा स्यात्। एतेन आनुपूर्वेण तत्र सन्निविष्टानां तासां संज्ञानां बाधनं यथा भवेत्। अर्थात गुणवचन संज्ञायाः चैताभि संज्ञाभि बाधनं यथा स्यात्। गुणवचन संज्ञायाः गुणवचन संज्ञाः तत्र गुणवाचिनायाः संज्ञाः वर्तन्ते। तत्र तस्याः संज्ञायाः एताभिनाम् एक द्रव्योपसेविनी संज्ञाभिः तत्र बाधनं यथा स्यात् एतदर्थं वर्तते। अत्र एतस्य तात्पर्यं वर्तते यत् यथा तत्र एक द्रव्यविषयिणी संज्ञा वर्तते डेथ इति संज्ञा कश्चित् वर्तते। तत्र तस्य तथा कुत्रापि नास्ति तर्हि तस्य न काचन संज्ञा भवति। स्त्रीवीक्षणं तत्र टाप् भवति। तथा तया तत्र एक द्रव्य संज्ञाया तत्र तया एक द्रव्य संज्ञाया सर्वनाम संज्ञायाः तत्र बाधा भवति। अतएव तत्र सर्वा इति भवति, विश्वा इति भवति। एवं रूपेण तासामपि संज्ञानां समावेशः स्यात्। एतदर्थं कृतं वर्तते। अनेन ज्ञायते याः संज्ञाः केनापि सूत्रेण विहिताः वर्तन्ते परस्परं तत्र विरोधः नास्ति, कार्यविरोधोऽपि नास्ति। तासां संज्ञानां समावेशः आरम्भ सामर्थ्यात् भवति। आकारादिक संज्ञा इत्यस्य सूत्रस्य सत्त्वेऽपि एतस्य तात्पर्यमागतम्। इत्थम् आकारादिक संज्ञा इति सूत्रस्य सम्यक्तया व्याख्यानं भगवता भाष्यकारेण वैशद्येन विहितं वर्तते। अधुना परं सूत्रं वर्तते विप्रतिषेधे परं कार्यम्। तुल्यबलविरोधे परं कार्यं स्यात् इति वृत्तिः एतस्य सूत्रस्य अत्र वर्तते। तत्र सिद्धान्तकौमुद्यां तुल्यबलविरोधे परं कार्यं स्यात्। अत्र एतस्य सूत्रस्य व्याख्यानम् एतस्मिन् ग्रन्थे कथं विहितं वर्तते इतावत् विचारणीयमस्ति। यतोहि अत्र सूत्रे भूयान् विचारः वर्तते एतस्मिन् विषये। अतः प्रथमः एव प्रश्नः भवति एतस्मिन् सूत्रे भाष्यकारस्य विप्रतिषेध इति कोऽयं शब्दः। विप्रतिषेध इति शब्दस्य किं तात्पर्यं वर्तते? कैयटः एतस्य तात्पर्यं वक्ति आचार्यवचनानां सर्वेषां प्रामाण्याभ्युपगमात्
लौकिकार्थस्य विरोधवाचिनः विप्रतिषेधशब्दस्य इह ग्रहणं न संभवति इति मत्वा विप्रतिषेध इत्यस्य तात्पर्यम्। विप्रतिषेधः विपूर्वक प्रतिपूर्वक सिद्ध धातोः अत्र घय प्रत्यय कृते सति विप्रतिषेध शब्दः सिद्ध्यति। विप्रतिषिध्यते इति विप्रतिषेधः अर्थात यस्य सम्यक्तया प्रतिषेधः भवति सः विप्रतिषेधः इति लोके प्रसिद्धः। विशेषेण प्रतिषेधः विप्रतिषेधः। सः शब्दः विप्रतिषेध शब्दः तस्यैव प्रकृष्ट प्रतिषेधस्य वाचको वा वर्तते अथवा तस्य कश्चन अन्यः अर्थः, यतो हि लोके प्रसिद्धः यः अर्थः सः अर्थः न स्वीकृतः वर्तते। अतएव कैयटः कथयति आचार्यवचनानां सर्वेषां प्रामाण्याभ्युपगमात्। सर्वे शब्दाः प्रामाणिकाः आचार्य कथिताः सन्ति। तत्र बहुषु स्थलेषु लौकिकार्थस्य विरोधवाचिनः ते भवन्ति। अत्रापि किं विप्रतिषेधः लौकिकार्थस्य बोधकः आहोसित कस्यचित् अर्थविशेषस्य बोधकः वर्तते इति प्रश्नः अत्र वर्तते। भाष्यकारः तथैव समादधाति विप्रतिपूर्वासिदेः कर्मव्यतिहारे गुहे। कर्मव्यतिहारे इत्यस्य तात्पर्यं भवति व्यतिहार विशिष्ट क्रियावाचकः या सिद्ध धातु। व्यतिहार विशिष्ट क्रियावाचकः यः सिद्ध धातुः तस्मात् भावे अर्थे घय प्रत्ययः। अतएव भाष्यकारः कहते कर्म व्यतिहारे घय भवति। व्यतिहार विशिष्ट क्रियावाचकः यः सिद्ध धातुः प्रतिविपूर्वकः तस्मात् भावे घय प्रत्ययः भवति। अन्यः तत्र लोक प्रसिद्धार्थः तस्य नास्ति इति अर्थः। अत्र एतस्य अर्थः कः भवति? इतरेतर प्रतिषेधः अन्योन्य प्रतिषेधः। तदेव भाष्यकारः कथति इतरेतर प्रतिषेधः विप्रतिषेधः अन्योन्य प्रतिषेधः विप्रतिषेधः। अर्थात परस्परं शास्त्रयोः प्रतिषेधः। एकं शास्त्रम् अन्यशास्त्रस्य प्रतिषेधं विदधाति इति विप्रतिषेधः। अतएव एतस्य तात्पर्यं व्याख्याकारैः कृतम्। अन्यत्र लब्धावकाशयोः एकस्मिन् लक्ष्ये युगपत् प्रवृत्तिः विप्रतिषेधः इति विप्रतिषेधपदार्थस्य तात्पर्यं व्याख्याकारः बोधयन्ति। यच्च शास्त्रं प्रथमं शास्त्रं स्वकीये लक्ष्ये चरितार्थम् एवमपि अपरमपि शास्त्रं स्वकीये लक्ष्ये चरितार्थम् एकस्मिन् लक्ष्ये उभयोः शास्त्रयोः यदा समावेशः भवति कार्यविधानाय तदा तत्र तुल्यबलविरोधः भवति। तयोः किमपि एकमेव शास्त्रं कार्यं विदधाति अन्यत् शास्त्रं च निवर्तते इति एतस्य तात्पर्यमायाति। अतएव इतरेतर विप्रतिषेध कर्म व्यतिहारे तत्र घय प्रत्ययस्य विधानात् भावे अत्र इतरेतर प्रतिषेधः विप्रतिषेधः अन्योन्य प्रतिषेधः विप्रतिषेधः इति तात्पर्यम् अत्र भाष्यकारः तत्र कथितवान् विप्रतिषेधशब्दस्य। अत्र पुनः विचारः भवति अत्र कः पुनः विप्रतिषेधः। अर्थात अयं विचारः तु विप्रतिषेध पदार्थस्य व्युत्पत्ति विषयकः वर्तते, किन्तु विप्रतिषेध शब्दस्य तात्पर्यं किमस्ति तत्तु न अनेन भाष्यग्रन्थेन प्रतिपादितम्। अत्र
कात्यायनः कथयति द्वौ प्रसंगौ अन्यार्थौ एकस्मिन् सविप्रतिषेधः। द्वौ प्रसंगौ यद अन्यार्थौ भवतः एकस्मिंश्च युगपद प्राप्नुतः। द्वौ प्रसंगौ यद अन्यार्थौ भवतः। किं तात्पर्यम् एतस्य? अर्थात अत्र उभौ अपि शास्त्र विशेषौ स्वस्वलक्ष्ये चरितार्थौ भवतः। एकस्मिन् लक्ष्ये उभयोः संप्राप्तिः इति तात्पर्यम्। द्वौ प्रसंगौ अन्यार्थौ, द्वौ प्रसंगौ अर्थात शास्त्र प्रसंगौ अन्यार्थौ। अन्यार्थौ नाम भिन्ने भिन्ने लक्ष्ये उभयोः चरितार्थयोः एकस्मिन् लक्ष्ये तत्र उभयोः प्रसंगः सविप्रतिषेधः कथ्यते। भाष्यकारः तस्य कथनं व्याख्याति। द्वौ प्रसंगौ यत् अन्यार्थौ भवतः एकस्मिंश्च युगपद प्राप्नुतः सविप्रतिषेधः। कः पुनः अन्यार्थौ? क च एकस्मिन् युगपद प्राप्नुतः वृक्षाभ्यां वृक्षेषु इत्यन्यार्थौ। वृक्षेभ्य इत्यत्र युगपद प्राप्नुतः। वृक्षाभ्याम् अत्र सुपिच इति सूत्रेण दीर्घः संजातः वृक्षाभ्याम् इत्यत्र। वृक्षेषु इत्यत्र बहुवचने झल्लेत् इति सूत्रेण एतस्य विधानं संजातम्। वृक्षभ्यस् इत्यवस्थायाम् उभयोः अपि प्राप्तिः वर्तते। सुपि च इति दीर्घस्य प्राप्तिः न्यायादौ सुपि परे। एवमेव बहुवचने झल्लेत् इति सूत्रेण एतस्य प्राप्तिः वर्तते। अत्र बहुवचने झल्लेत् इति सूत्रं वृक्षेषु इत्यत्र चरितार्थम्। सुविच इति सूत्रं वृक्षाभ्याम् इत्यत्र चरितार्थम्। अत्र अन्यत्र लब्धावकाशयोः सुपि च बहुवचने झल्लेत् इति सूत्रयोः एकस्मिन् लक्ष्ये वृक्षेभ्यो इत्यत्र वृक्षभ्यस् इत्यवस्थायां युगपत् प्रवृत्तिः। सुपि दीर्घस्य प्रवृत्तिः, बहुवचने झल्लेत् तस्य प्रवृत्तिः। एतस्मिन् विषये परं भवति बहुवचने झल्लेत्। फलतः तेन अत्र एतस्य विधानं भवति तेन वृक्षेभ्यः इति सिद्ध्यति इति तात्पर्यं वर्तते भगवता भाष्यकारस्य। अत्र एवमेव विप्रतिषेधः कथ्यते। अतएव कैयटः व्याख्याति अन्यत्र सावकाशौ सविप्रतिषेधः युगपद यासौ प्राप्तिः सा विरोध निमित्तत्वात् अभेदोपचाराच्च विप्रतिशब्देन उक्ता। युगपद चासु प्राप्तिः तत्र शास्त्रयोः द्वयोः युगपद प्राप्तिः सा विरोध निमित्तत्वात् अभेदोपचारात् तत्र अभेदेन उभयोः संप्राप्तिः तत्र दृश्यते। अतः तत्र सा प्राप्तिः विप्रतिषेध शब्देन उक्ता वर्तते। तत्र परं कार्यं स्यात्, अत्र परं कार्यं भवति। अत्र प्रश्नः भवति अत्र किञ्च स्यात्, अर्थात् एतत् सूत्रं नारभ्येत तर्हि किं स्यात्? यदिदं नारभ्येत इति भावः किञ्च स्यात्? एतस्मिन् विषये कात्यायनः कथयति यस्मिन् युगपद संभवात् पूर्व प्राप्तेरुभय प्रसंगः। तो यस्मिन् एकस्मिन् युगपद असंभवात्, एकस्मिन् लक्ष्ये उभयोः शास्त्रयोः संप्राप्तिः विधानं वा तत्र असंभवं वर्तते। एक कालावच्छेदेन पूर्वस्याश्च परस्याश्च प्राप्तेः उभय प्रसंगः, उभयोः प्रसंगः भवति। तत्र यत्र उभयोः प्रसंगः तत्र परं कार्यं भवति। यथा वृक्षेभ्यः इत्यत्र उक्तम् आसीत् पूर्वं
एकस्मिन् युगपद असंभवात् पूर्व प्राप्तेः उभय प्रसंगः, पूर्वपर प्राप्तेः उभय प्रसंगः इति तत्र एतस्य वर्णाय अत्र एतद् सूत्रम् आवश्यकं वर्तते। प्रश्नः भवति पुनः, इदं विप्रतिषिद्धं यत् उच्यते एकस्मिन् युगपद असंभवात् पूर्वपर प्राप्त उभय प्रसंगः इति, कथं हि एकस्मिन् युगपद संभवः, युगपद संभवः पूर्वस्यास्य परस्यास्य प्राप्तेः उभय प्रसंगः स्यात्। अत्र एतादृशी स्थितिः कथं भवति यत् एकस्मिन्नेव लक्ष्ये एक कालावच्छेदेनैव तत्र उभय प्रसंगः स्यात्, पूर्वस्यापि स्यात् परस्यापि स्यात्, प्राप्तेः उभय प्रसंगः स्यात्। उच्यते तत्र इदं विप्रतिषिद्धं यदुच्यते एकस्मिन् युगपद असंभवात् पूर्वपर प्राप्ते उभय प्रसंगः इति यत् कथनं वर्तते तत् कथं एकस्मिन् युगपद असंभवः स्यात्, पूर्वस्यास्य परस्य प्राप्ते उभय प्रसंगः स्यात्। भवतानाम् उभय प्रसंगः अर्थात् का तत्र कथम् एतत् कथनं वर्तते। उच्यते नैतद् विप्रतिषिद्धं यदुच्यते एकस्मिन् युगपद असंभवात्, कार्ययोः युगपद असंभवः शास्त्रयोः उभय प्रसंगः, अर्थात् कार्ये युगपद तत्र असंभवः भवति किन्तु शास्त्रे उभय प्रसंगः भवति। कथं भवति, पर्यायेण शास्त्रयोः प्राप्ते उभय प्रसंगः इति कथनस्य तात्पर्यं वर्तते। यथा त्रिजादिभिः तुल्यं पर्यायः प्राप्नोति, यथा सूत्रं वर्तते णौल् त्रिचौ, अत्र णौल् प्रत्ययस्य प्राप्तिर्भवति त्रिच् प्रत्ययस्य। उभय प्रसंगे पर्यायेण एकदा णौल् प्रत्ययः एकदा त्रिच् प्रत्ययः, एवं त्रिजादिभिः तुल्यम् इत्यस्य तात्पर्यं वर्तते। तत्र एवमेव यथा पूर्वपर शास्त्रयोः प्राप्तिः, पूर्वशास्त्रं भवति अनन्तरं परशास्त्रं भवति, उभयोः प्रसंगः स्यात्। एवं त्रिजादिभिः तुल्यम् एवं रूपेण समाधानं जातम्। तत्र प्रश्नः भवति, किं कारणं त्रिजादयः पर्यायेण भवन्ति। अत्र कः एवं विभूतः हेतुः यत् त्रिजादिप्रत्ययाः पर्यायेण भवन्ति, एकदा णौल् प्रत्ययः एकदा त्रिच् प्रत्ययः एवमेव तत्र अच् प्रत्ययः, कथं तत्र एतेषां स्थितिः तथा वर्तते। उच्यते अनवयप्रसंगात् प्रतिपदं विधेश्च, अनवयवेन प्रसज्यन्ते प्रतिपदं च विधीयन्ते। तत्र अनवयवेन प्रसज्यन्ते, अनवयेन प्रसज्यन्ते इत्यस्य किं तात्पर्यम्, अर्थात् सर्वव्यक्तिद्वेषेण शास्त्रस्य प्रवृत्तिर्भवति। एक व्यक्तिद्वेषेण शास्त्रप्रवृत्तिर्नास्ति अत्र। यदा सर्वव्यक्तिद्वेषेण शास्त्रप्रवृत्तिः वर्तते तदा प्रत्येकं व्यक्तेः तस्य प्रत्ययानां तथा विधानं भवितुमर्हति इत्यर्थः। अत्र प्रतिपदं च विधीयन्ते, सर्वव्यक्तिद्वेषेण शास्त्रप्रवृत्तिः भवति किन्तु विधानं प्रतिपदं विधेः। तेन अत्र किं भवति, अनेन तत्र उत्सर्गापादवैधर्म्यं दर्शयति। अत्र कश्चन उत्सर्गः कश्चन तत्र अपवादः, तर्हि यः उत्सर्गः वर्तते सः प्रतिपदं न विधीयते। फलतः अत्र पर्यायप्रसंगे यदा पर्यायस्य प्रसंगः भवति तदा एतत् सूत्रं नियमार्थं भवति, उभयोः प्रसंगे परं भवति न पूर्वम् इति। एतत् सूत्रारम्भः च पूर्वस्य लक्षणस्य तत्र अनारम्भः भवति इति उच्यते। अतएव एतस्य विषये अत्र परिभाषा भवति, सकृद्गतो विप्रच्छेदे यद्बाधितं तद्बाधितमेव, तेन परकार्ये संजाते पुनः अपि पूर्वकार्यस्य प्रसंगः न भवति, सर्वगतो विप्रच्छेदे यद्बाधितं तद्बाधितमेव इति परिभाषायाः स्मरणात् अग्रे तस्याः परिभाषायाः विषये तथा विचारः भवितुमर्हति। एवं रूपेण अत्र समाहितं भगवता भाष्यकारेण पुनः अपि तत्र विचारः भवति
अप्रतिपत्तिर्वा उभयोः तुल्यबलवत्वात्। अप्रतिपत्तिर्वा तत् प्रतिपत्तिरेव न भवति उभयोः। अप्रतिपत्तिर्वा पुनः उभयोः शास्त्रयोः स्यात्। उभयोः शास्त्रयोः पुनः अप्रतिपत्ति स्यात्। तत्र किं कारणं? तुल्यबलत्वात्। तुल्यबले हि उभय शास्त्रे, अर्थात् तत्र उभय शास्त्रे तुल्यबले वर्तेते। यथा वृक्षेभ्यः इत्यस्य विषये सुपिच इति शास्त्रम्, अपि च बहुवचने झल्लेत् इति शास्त्रं तुल्यबले वर्तेते। तत्र तुल्यबले उभय शास्त्रे तद् यथा द्वयोः तुल्यबलयोः एकः प्रेष्यो भवति स तयोः पर्यायेण कार्यं करोति। अत्र एवं भवति, कश्चन एवं भूतः स्वामी यस्य द्वौ तत्र कश्चन एवं भूतौ द्वौ स्वामिनौ तत्र एवं तत्र तस्य एकः एव सेवकः, सः तत्र प्रथमः स्वामी कथयति भवान् उत्तरस्यां दिशि गत्वा एतत् कार्यं विदधातु। अपरश्च कथयति दक्षिणस्यां दिशि अस्माकम् एतत् कार्यं वर्तते, तद् भवान् करोतु। तो एक कालावच्छेदेन सः दक्षिण दिशि उत्तर दिशि वा न गन्तुमर्हति इति कृत्वा कयुश्चित् कार्यं न विदधाति। किन्तु यदा इत्थं भवति, भवान् उत्तरस्यां दिशि गच्छति, एतत् कार्यविधानाय ममापि एतत् कार्यं वर्तते, तस्यापि तत्र विधानं भवान् करोति इति कृत्वा सः पूर्वं प्रथमस्य कार्यं करोति, अनन्तरं द्वितीयस्य कार्यं करोति। एवमेव तत्र अत्रापि भगवता भाष्यकारेण सूच्यते द्वयोः तुल्यबलयोः एकः प्रेष्यो भवति स तयोः पर्यायेण कार्यं करोति। यदि एकस्यां दिशि एव कार्यद्वयस्य सति वर्तते, ततः प्रथमस्य प्रथमं द्वितीयस्य अनन्तरं तत्कार्यं विदधाति सः सेवकः। किन्तु यदा तु तौ उभौ युगपत् प्रेषयतः नानादिक्षु च कार्ये भवतः स्यात्, तदा यद् असौ अविरोधार्थी स एवं न करोति, यः प्रथमम् आदिष्टवान् तस्य कार्यं करोतु नाम, अनन्तरं तत्र समयस्य अभावात् शक्तेर्वा अभावात् तत्र अन्यस्य कार्यं न करोति। यस्य कार्यं न कुर्यात् स रुष्टः स्यात्। किन्तु अयं किं वाञ्छति? उभयोः अविरोधं वाञ्छति इति कृत्वा उभयोरपि कार्यं न विदधाति। कथयति कालावच्छेदेन भवतोः कार्यकरणे सामर्थ्यं मयि नास्ति इति कृत्वा सः उभयोः कार्यं न करोति। किं पुनः कारणम् उभयोर्न करोति? प्रश्नः भवति। तत्र भिन्नकाले कुर्यात्। तो कथयति यौ उपद्याः सम्भवात्, एक कालावच्छेदेनैव कार्यद्वयस्य कार्यविधानाय सः अदिष्टः भवति। अतः उभयोः कार्यं न करोतु, उभयोः अविरोधी स वर्तते। नास्ति यौ उपद्येन सम्भवः। एक कालावच्छेदेन भिन्न तत्र दिक्षु यत् कार्यं वर्तते तस्मिन् विषये तस्य प्रवृत्तिः न भवितुमर्हति इति कृत्वा सः कार्यं न करोति। नास्ति यौ उपद्येन तत्र प्रतिपत्त्यर्थं वचनं, तस्यैव प्रतिपत्त्यर्थं वचनं वर्तते। यदा नानादिक्षु कार्यं वर्तते, तत्र परस्य यत् कार्यं तत् प्रथमं कुर्यात्, एवं तात्पर्यं भवति। तदर्थमेवमेव अत्रापि सूत्रं वर्तते। तत्र प्रतिपत्त्यर्थम् इदं वक्तव्यम्, एतत् सूत्रं वक्तव्यम्। एतस्मिन् विषये एव तत्र भवति पुनः प्रसङ्गविज्ञानस्य। तत्र परस्य कार्यं करोति, अनन्तरं सति सम्भवे द्वितीयस्यापि कार्यं करोति, प्रथमस्य कार्यं करोति, अर्थात् पूर्वस्य कार्यं करोति। अत एव अत्र परिभाषाद्वयस्य प्रतिपत्तिर्जायते तत्र एतस्मात् सूत्रात्। इत्थं विचारः दृश्यते। अत्र पुनरपि एकः विचारः आयाति, भवतु एवं कुत्रचित् तत्र भिन्न विषय तत्र स्थितिः अपि दृश्यते। तव्यदादीनां तु अप्रसिद्धिः। तथा एकमेव सूत्रं तव्यत् तव्यानीयरः इति सूत्रं वर्तते।
धातोः भावे कर्मणि च तत्र तव्य प्रत्ययः तद्यत् प्रत्ययः अनियर प्रत्ययः एतेषां विधानं भवति। तो तव्यादादीनां तु कार्यस्य अप्रसिद्धिः अत्र एतेषां कार्याणां तत्र अप्रसिद्धिः स्यात्। नै किञ्चित् तव्यदादिषु नियमकार्यशास्त्रम् आरभ्यते येन तव्यादयः स्युः। यथा अत्र तुल्य तत्र विप्रषेधे परमकार्यमिति सूत्रं वर्तते तथा तव्यदादिविषये एतत् सूत्रं किमपि नास्ति यत् प्रथमं तव्यत् प्रत्ययः भवतु अनन्तरं तव्य प्रत्ययः भवतु अनन्तरम् अनियर् प्रत्ययः भवतु। अनियर् प्रत्ययः प्रथमं कथं न भवेत् तव्य प्रत्ययः कथं न भवेत् एवमेव तत्र तव्यत् प्रत्ययः कथं न भवेत्। यद्यपि तत्र अर्थे दोषः नास्ति किन्तु स्वरे दोषः। अत्र तव्यत् प्रत्यय इति स्वरितमिति स्वरितत्वं जायते तव्य प्रत्यय विधाने तत्त्वं जायते एवं अनियर् प्रत्यय विधाने तत्र रेफेत् संज्ञकः यः स्वरः तस्य प्राप्तिर्भवति। एवं रूपेण तत्र स्वरे तेषां तत्र भिन्नता भवति। अर्थे भिन्नता न स्वरूप भिन्नतापि तव्यत् प्रत्ययेन भवितुमर्हति। किन्तु अत्र कस्य विधानं पूर्वं भवतु इति तावत् तत्र किमपि शास्त्रम् एतस्य बोधकं नास्ति इति प्रश्नः। तो किंचित नहीं किंचित तव्यादिषु नियमकार्यशास्त्रम् आरभ्यते येन तव्यादयः स्युः यश्च भवता हेतुर्विप्रतिष्ठः अप्रतिपत्तिर्वा उभयोः तुल्यबलत्वात् इति तुल्यः स तव्यादादिषु। अत्रापि तथैव स्थितिः वर्तते अत्रापि अप्रतिपत्तिः स्यात् इत्यर्थः। अत्र भाष्यकारः एतस्य सम्यक् समाधानं प्रस्तौति। उच्यते नैष दोषः अनवकाशः तव्यादयः तव्यदादीनां तत्र कुत्रापि इतः पूर्वं विधानं नैव जातम्। अतः एते अनवकाशाः सन्ति उच्यन्ते च तेषां विधानमपि कथ्यते। फलतः एते वचनात् भविष्यन्ति धातोः। तर्हि कथं स्युः कश्च एवं भूतः तत्र नियमः येन नियमेन तेषां तथा विधानं भवेत्। अत्र भवान् कथयति वचनात् भविष्यन्ति। कथं वचनात् भविष्यन्ति एते? भाष्यकारः समादधाति अस्ति यत्र नियमः कश्चन पूर्वं तत्र दर्शितः नियमः वर्तते। कः? यश्च भवता हेतुर्व्यपदिष्टा त्रिजादिभिः तुल्यं पर्यायः प्राप्नोति। भवता एव पूर्वं तत्र हेतुः नियमः विपदिष्टः त्रिजादिभिः तुल्यं पर्यायः प्राप्नोति। यथा त्रिजादि प्रत्ययाः पर्यायेन भवन्ति अत्रापि एते तव्यादयः अपि तत्र पर्यायेण भविष्यन्ति न कश्चन दोषः। तुल्यः स तव्यदादिषु एतावदिह सूत्रं विप्रषेधे परं कार्यमिति भवति। एतेषां तत्र लक्ष्याणाम् एवं भूतानां सिद्धे एतत्सूत्रम् आवश्यकं वर्तते। अतएव अनेन सूत्रेण परिभाषा द्वयोः अपि परिभाषयोः तत्र प्रसंगः भवति अर्थात् परिभाषयोः सिद्धिर्जायते। अतएव भाष्यकारः कथयति पठिष्यति हि आचार्यः सकृद्गतौ विप्रतिषेधे यत् बाधितं तत् बाधितमेव। अत्र पठिष्यति हि आचार्यः इति शब्दः वर्तते। अत्र आचार्य शब्दः कस्य वाचकः? यतोहि सकृद्गतौ विप्रतिषेधे बाधितं तत् बाधितमेव इति वचनं पाणिनीयं नास्ति कात्यायनस्यापि नास्ति। तर्हि एतद्वचनं कस्य भवति? एवमेव तत्र पुनश्च पठिष्यति पुनः प्रसंगविज्ञानात् सिद्धमिति एतस्मिन् विषये विचारणीयमस्ति। यत् पूर्वम् एताः सर्वा अपि परिभाषाः आचार्येण ब्याडिना सङ्कलिताः कथिताश्च वर्तन्ते। ब्याडिः दाक्षायणः
पाणिनेः मातुलः इति प्रसिद्धिः वर्तते। तस्यापि स्मरणं भाष्यकारः यथा प्रसंगं विदधति एवमेव अत्रापि आचार्यपदेन तेषामेव ग्रहणं भवति इति अनुमीयते। यद्यपि अत्र आचार्यपदेन कस्य ग्रहणम् इति विषये अत्र तु केवलम् आचार्यपदेन वार्तिककारस्य कथनं भवति इति नागेशभट्टः कथयति। भाष्ये आचार्यः वार्तिककारः अर्थात् वार्तिकरूपेणापि एताः परिभाषाः पठिताः सन्ति अस्मात् हेतोः वार्तिक, परन्तु वार्तिककारात् पूर्वमपि कात्यायनस्य सति वर्तते। अतः अत्र नारायण वार्तिकारात् पूर्वमेव तत्र व्याडेः स्थितिः वर्तते। अतः व्याडेः तत्र कथनम् अपि करणीयम्। किन्तु नागेशभट्टः अत एव अत्र आचार्यः वार्तिककारः इति कथयति यत् वार्तिककारेण एतस्मिन् भाष्यग्रन्थे एतस्याः परिभाषायाः अथवा एवं भूतानां परिभाषाणां तत्र उल्लेखनं विहितम्। तस्मात् हेतोः आचार्यः वार्तिककारः इति नागेशस्य कथनं वर्तते। पठिष्यति हि आचार्यः सकृद्गतौ विप्रच्छेदे यद्बाधितं तद्बाधितमेव, अर्थात् सकृद्गतौ विप्रतिषेधे यत् पूर्वं बाधितं भवति तद्बाधितमेव भवति, पुनः तस्य विधानं तेन सूत्रेण न भवितुमर्हतीति आयाति अनया परिभाषया तात्पर्यम्। किन्तु अग्रेपि वर्तते पुनश्च पठिष्यति पुनः प्रसंगविज्ञानात् सिद्धं परशास्त्रस्य सिद्धे शास्त्रेण कार्यस्य विधानेपि कदाचित् प्रसंगविज्ञानात् पूर्वशास्त्रेणापि कार्यविधानं क्वचित् दृश्यते इति धिया पुनः प्रसंगविज्ञानात् सिद्धम् इति भगवता भाष्यकारेण अत्र प्रतिपादितम्। अत्र प्रश्नः भवति यत् अनयोः परिभाषयोः यत् कथनं वर्तते सकृद्गतौ विप्रच्छेदे बाधितं तद्बाधितमेव पुनः प्रसंगविज्ञानात् इति, तत्र किं पुनः यथा सूत्रेण उभयं लभ्यम्, उभयोः तत्र लाभः केवलम् अनेनैव सूत्रेण भवितुमर्हति वा इति प्रश्नः। भाष्यकारः समाददाति लभ्यमित्याह, अर्थात् तथा लाभः भवितुमर्हति। कथम्? इह भवता द्वौ हेतु उपद्व्यपदिष्टौ। अत्र भवता प्रथम पक्षवादिना द्वौ हेतौ व्यपदिष्टौ। कौ द्वौ हेतु? प्रथमः हेतु भवति त्रिजादिभिः तुल्यं पर्यायः प्राप्नोति च, अर्थात् यत्र अनेके प्रत्ययाः बोधिताः भवन्ति तत्र युगपदसम्भवात् तत्र प्रथमः उक्तः प्रत्ययः प्रथमः, द्वितीयः द्वितीयः, तृतीयः तृतीयः, एवं तत्र क्रमेण भवन्ति, पर्यायेण भवन्ति, एककालावच्छेदेन भवन्ति। एवं द्वितीयः हेतुः दत्तः अप्रतिपत्तिर्वा उभयोः तुल्यबलत्वात् इति, अर्थात् उभयोः तुल्यबलत्वात् एककालावच्छेदेन अप्रतिपत्तिर्भवति इति कृत्वा परस्परं कार्यं भवति। तद्यथा तावद् एष हेतु त्रिजादिभिः तुल्यं पर्यायः प्राप्नोति इति तदा विप्रतिषेधे परम् इत्यनेन किं क्रियते? यदा तावत् अयं हेतुः भवति त्रिजादिभिः तुल्यं पर्यायः प्राप्नोति, यथा त्रिजादिवत् अत्र पर्यायः भवति, तर्हि विप्रतिषेधे परं कार्यम् इति सूत्रस्य का आवश्यकता भवति? तस्मिन् समये उच्यते नियमः क्रियते विप्रतिषेधे परमेव भवति। यत्र विप्रतिषेधः तत्र परमेव कार्यं भवति, पूर्वं कार्यं न भवति। तदा एतत् उत्पन्नं भवति सकृद्गतौ विप्रतिषेधे बाधितं तद्बाधितमेव इति परिभाषा जायते। यथा यस्य पूर्वं बाधा भवति तद्बाधितमेव भवति, पुनः तेन कार्यस्य सम्पन्नता न जायते। किन्तु यदा तु एष हेतुः अप्रतिपत्ति उभयोः तुल्यबलत्वात् इति तदा यदा तु एष हेतुः अप्रतिपत्तिः उभयोः तुल्यबलत्वात् इति वर्तते, तदा विप्रतिषेधे परम् इत्यनेन किं क्रियते?
उच्यते द्वारं क्रियते। विप्रच्छेदे परं तावत् भवति तस्मिन् कृते यदि पूर्वमपि प्राप्नोति तदपि भवति। इत्यर्थेन परं भवति इति निश्चप्रचम्। किन्तु तस्मिन् कृते यदि पूर्वशास्त्रस्यापि प्राप्तिर्भवति तदा पूर्वशास्त्रमपि भवति, तदा एषा परिभाषा सिद्धा भवति, पुनः प्रसङ्गविज्ञानात् सिद्धमिति। एवम् अत्र उभयोः परिभाषयोः सिद्धिः अनेन सूत्रेण अनया रीत्या भवति इति अत्र प्रतिपादितं भगवता भाष्यकारेण। अत्र भूयान् विचारः कैयट ग्रंथे नागेश ग्रंथे वर्तते। सोऽपि विचारः अतीव शोभनः वर्तते, तस्य ज्ञानम् अस्माभिः करणीयम्। सकृद्गीतौ इति विषये कैयटः कथयति, यथा कुरुतात् त्वम् इति हेर्लुक् च प्राप्नोति तातं च। अत्र कुरुतात् इति रूपं भवति। तत्र विधिलिङ्गकारे आशिष्यार्थे तत्र तातं भवति, तुयस्तातङ्गस्य शनत्रस्याम्। अथ च तत्र सेर्ह्यपिच् इति सूत्रेण अत्र हि भवति। कुरुतात् त्वं हेर् अत्र अर्थात् अत्र कुरुतात् इत्यत्र तातङ्ग इत्यस्य प्राप्तिः भवति, हेर्लुक् इत्यस्य प्राप्तिः भवति। हेर्लुक् च प्राप्नोति तातङ्ग च, तत्र परत्वात् तङ् भवति, तेन कुरुतात् इति भवति। तस्य स्थानीयद्भावात् पुनः तत्र लुङ् न भवति, लुङ् न प्रवर्तते, अर्थात् लुक् न प्रवर्तते। स्थानीयद्भावात् तस्य लुक् स्यात्, तत्र लुक् न प्रवर्तते इति तात्पर्यं भवति। सकृतो विप्रच्छेदवदाधितमेव एवं तत्र भवति। अर्थात् यदा हेर्लुक् इत्यस्य बाधा पूर्वं सञ्जातः तो तातङ्गे सति स्थानिवद्भावात् पुनः अतो हे सूत्रेण तत्र तात इत्यस्य लुक् न भवति, तेन कुरुतात् इत्येव रूपं जायते। यदा यतो हि तातङ्ग इत्यस्य प्रवृत्तिः वैकल्पिकी वर्तते, फलतः यस्मिन् समये तातङ्ग न भवति तदा हि इत्यस्य लुकि सति कुरुतात् रूपत्वेन सिद्ध्यति। अग्रे तत्र उक्तं वर्तते द्वारम्। द्वारम् इत्यस्य किं तात्पर्यम्? अप्रतिपत्त्यपनयेन परशास्त्रप्रवृत्तेः द्वारम् उपायः क्रियते। द्वारं नाम उपायः, अर्थात् अप्रतिपत्त्यपनयनेन या अप्रतिपत्ति अत्र वर्तते तस्य अपनयनेन परशास्त्रप्रवृत्तेः तत्र यद्द्वारं वर्तते तादृशं द्वारः उपायः क्रियते इति यावत्। तेन पुनः प्रसङ्गविज्ञानात् इत्यस्य सिद्धिर्भवति। यथा ईजतु इत्यत्र परत्वात् सम्प्रसारणे कृते द्विर्वचनं भवति। यथा यज् धातुः वर्तते, तस्मात् तत्र लेट् लकारः द्विवचने तत्र अत्र तस् इत्यस्थाने अतुस् इति आदेशः यज् अतुस् इति भवति। अत्र द्वित्वस्य प्राप्तिर्भवति, सम्प्रसारणस्य प्राप्तिर्भवति। अत्र किं भवति? परत्वात् अत्र सम्प्रसारणं जायते, सम्प्रसारणस्य अनन्तरं तत्र द्वितीयस्य प्रवृत्तिर्भवति, तेन ईजतु हि रूपं जायते। यतोहि यदा तत्र सम्प्रसारणं भवति यज् अतुस् इत्यत्र यकार सम्प्रसारण समासपूर्वरूपे कृते इज अतुस् इति भवति। तत्र पुनः प्रसङ्गविज्ञान इति रीत्या अत्र द्वितीये सति इज अतुस् तत्र हलादिशेषे सवर्णदीर्घे सति ईज अतुस् इति वर्णसम्मेलने सति ईजतु हि रूपं जायते। अत्र परत्वात् अत्र द्विवचनमपि भवति। परत्वात् सम्प्रसारणे कृते द्विवचनमपि भवति। लक्ष्यानुरोधेन व्यक्त्याकृति पदार्थाश्रयणात् अनयोः परिभाषयोः विषय विभाग अवसेयः इत्यर्थः।
लक्ष्यानुरोधः यादृशं लक्ष्यं यत्र जातिपक्षम् आदाय लक्ष्यसिद्धिः भवितुमर्हति तत्र जातिपक्षः आश्रियते यत्र व्यक्तिपक्षम् आदाय तत्र लक्ष्यस्य सिद्धिः तत्र व्यक्तिपक्षः आश्रियते इति तात्पर्यम्। इत्थं तत्र कार्यद्वयस्य सिद्धिर्जायते उभयो तत्र परिभाषयोः स्वीकारेण एतस्मिन् विषये नागेशस्य कः विचारः वर्तते तावत् विचारणीयम् अस्ति। नागेशः कथयति यथेति इति विषये यथा इति लिखितं वर्तते। यथा यथा इति शब्दः समागतः वर्तते यथेति यथा यथा गुरुतात्वम् इति हेर्लुक् इति कैयटग्रन्थः वर्तते तत्र न च लुक् कृताकृत प्रसंगित्वेन नित्यः एवमपि वर्तते यथा तत्र या हेर्लुक् वर्तते स यदा हि स्यात् तदा हेर्लुक् इति प्राप्नोति तस्य तातङ् प्राप्नोति हेर्लुक् इति प्राप्नोति चेत् इत्थम् उच्यते तातङ् कृते तस्य स्थानिवत्वात् तत्र हि त्वम् आदाय हेर्लुक् स्यात् अतः तातङ् सपि सत्यपि अत्र लुगः प्राप्तिः तातङ्गः असत्यपि तत्र लुगः प्राप्तिः तो तत्र कृताकृत प्रसंगे नित्यते परत्वान् नित्यं बलवत् इति कृत्वा लुगेव स्यात् तातङ् न स्यात् इत्येव वक्तुं शक्यते इति कथनस्य आशयः न च लुक् कृताकृत प्रसंगित्वेन नित्यः शब्दान्तर प्राप्त तस्यापि अनित्यत्वम् यतोहि तातङ् सरे तात इत्यस्य लोपस्य स्थितिर्भवति तातङ् अभावे हि इत्यस्य लोपः भवति शब्दान्तरस्य प्राप्तेः तो शब्दान्तरस्य प्राप्ति अत्र शब्दान्तरस्य प्राप्त्वात् अनित्यं भवति इति कृत्वा अत्र परस्यैव बलवत्ता सिद्ध्यति तात्पर्यम्। न च अन्तरङ्गानपि विधीन् बहिरङ्गो लुक् बाधते अत्र न च अन्तरङ्गानपि इति न्यायात् कैमितिकन्यायेन परादपि लुकः बलवत्वम् इत्यबलवत्वेन इदम् अयुक्तम् इति वाच्यमिति कथनस्य तात्पर्यं वर्तते अर्थात् लुक् सर्वथा बलवान् भवति अतः अत्रापि लुकः प्रवृत्तिः स्यात् तातङ् न स्यात् इति कथनस्य तात्पर्यं वर्तते तदपि उचितं नास्ति परिभाषाणाम् इष्टसिद्धिमात्रफलकत्वात् परिभाषाणां प्रयोगः किमर्थं भवति इष्टसिद्धये तो यया परिभाषया इष्टसिद्धिर्भवति तत्रैव सा परिभाषा प्रवर्तते यत्र इष्टस्य सिद्धिर्न भवति तत्र न प्रवर्तते इत्यर्थः। ईजतु इति विषये तत्रापि कश्चन विचारः न च पूर्वं द्वित्वात् प्रवृत्तौ अपि वचिस्वपि इति लिट्टभ्यासस्य इति संप्रसारणाभ्याम् इष्टं सिद्ध्यति इति वाच्यम् अर्थात् पूर्वं द्वित्व प्रवृत्तौ द्वित्वस्य संजातेपि संप्रसारणस्य अनन्तरं संप्रसारणं स्यात् तर्हि का हानिः रूप सिद्धि स्यादेव इति कस्यचित् कथनं वर्तते। उच्यते न संप्रसारणे इति निषेधेन अभ्यासः संप्रसारणानापत्तेः अत्र किं स्यात् चेत् पूर्वं उक्तं स्यात् यज अतुस् इति रूपं भवेत् अत्र अनन्तरं तत्र किं भवति अत्र यदा पूर्वं द्वित्वस्य प्रवृत्तिः स्यात् तो बचिष्वपि यजादीनां लिट्टभ्यासस्य अनेन यत् संप्रसारणं भवति तत्र न संप्रसारणनिषेधेन अभ्यासस्य संप्रसारणानापत्तेः अभ्यासस्य संप्रसारणं स्यात् पुनः यज् इत्यस्य संप्रसारणस्य तत्र इज अतुस् इति स्यात् यदा यकारस्य संप्रसारणं विधीयते लिट्टभ्यासस्य इत्यनेन तदा संप्रसारणम् इत्यनेन निषेधात् यकारस्य अभ्यासगतस्य संप्रसारणं स्यात् तेन एजतु हि रूपं स्यात् ईजतु हि रूपं न भवेत् इति तात्पर्यं वर्तते। व्यक्त्याकृति केचित्तु न हि व्यक्तिपक्षे सर्वं शास्त्रं व्याप्नोति व्यक्तिपक्षे केचन कथयन्ति व्यक्तिपक्षे सर्वं शास्त्रं न व्याप्नोति न ति जातिपक्षे इत्यत्र मानमस्ति पक्षद्वयेपि सर्वव्यक्तिः एकस्य सूत्रे भाष्ये स्पष्टमुक्ता पक्षद्वयेपि अर्थात् जातिपक्षेपि एव तत्र व्यक्तिपक्षेपि तत्र सर्वपक्षव्याप्तिः पक्षद्वयेपि सर्वव्याप्तिः
स्वरूपाणेषु युक्तो भाष्यकारेण स्वीकृता वर्तते। न ब्राह्मण हन्यात् इत्यादौ सर्वब्राह्मण हनन निषेधात् जातिपक्षस्य आश्रयण भवति एवं भाष्यकारेण स्पष्टम। तथा एवं च किंच भाष्यम पक्षद्वय साधारण दृष्टांत भेदेन पर्याय प्रतिपत्ति ये प्राप्ते तदाश्रयेण तद्वचनोत्पत्ति परम न तो जाति व्यक्त्याश्रयेण श्रयेण इति स्पष्टम। तात्पर्यं किं वर्तते? यत्र पक्षद्वयं पक्षद्वय साधारणेन क्वचित् व्यक्तिपक्षमादाय लक्ष्यसिद्धिः क्वचित् जातिपक्षमादाय लक्ष्यसिद्धिः। यं पक्षमादाय लक्ष्यसिद्धिर्भवति सह पक्ष आश्रयणीयः इति भाष्यकारस्य तात्पर्यं वर्तते। अतएव पक्षद्वय साधन दृष्टान्त भेदेन पर्याया प्रतिपत्ति ये प्राप्ति तत्र पर्यायस्य अप्रतिपत्ति प्राप्ता भवति तत्र तदा तदा तत्र वचनोत्पत्ति परम तत्र तद्वचनोत्पत्ति परम अर्थात तत्र व्यक्ति पक्षाश्रयणेन कार्यं करणीयं जाति पक्षाश्रयणेन तत्र कार्यं न भवति। यत्र जाति पक्षाश्रयणेन कार्यसिद्धिः तत्र जाति पक्षम् आश्रित्य कार्यं सिद्धं तत्र कार्यसिद्धिः करणीया। अतएव अत्र अन्यथा जाति पक्ष प्रवृत्ताम् अप्रतिपत्तिम् उपक्रम तब्यादिषु दोषाशंकं परम भाष्यम असंगम स्यात्। जाति पक्षाश्रयणेन अत्र तस्य अप्रतिपत्तिम् उपक्रम्य तावदिषु दोषाशंका विधानं तत्र भाष्यकारस्य संगतः। अनवकाशत्वात् एतेषाम् अनवकाशत्वेन एषां न परत्वेन व्यवस्था। अनवकाशत्वात् अत्र परत्वेन व्यवस्था न भवितुमर्हति। फलतः अत्र जातिपक्षाश्रयणेन तेषां तथा विधानम् असंगतं स्यात्। अतः अत्र त्रिजाति अत्र व्यक्तिपक्षम् आश्रित्यैव कार्यं तत्र भवति। एकदा तब्यत् प्रत्ययः एकदा तब्य प्रत्ययः एकदा त्रिच् प्रत्ययः एवमेव तत्र अनियर प्रत्ययः एतेषां तथा विधानं भवति। नै त्रिजादयः व्यक्तिपक्षे सर्वविषयाः अपि त्रिजातिपक्षे त्रिजादयः व्यक्तिपक्षे एव तत्र एतेन भवन्ति अपि तु जातिपक्षेपि एतेषां विधानं भवति। व्यक्तिपक्षेपि अन्वे तत्र अन्य व्यक्तिविषयलाभेन चरितार्थस्य इदं व्यक्तिर् विरोधात् स्वविषयकं न कल्पयति एवं रूपेण तत्र उत्पत्ति भवति। अर्थात् यस्मिन् पक्षे तत्र कार्यं भवति स एव पक्षाश्रयणीयः। एवं जाति पक्षे तज्जात्याश्रय तद्व्यक्तेः ज्ञानं भवति। जाति पक्षेपि सर्वं कार्यं जात्या न भवति अप्रति जात्याश्रय व्यक्तिविशेषेण तत्कार्यं समुपपद्यते इति भाष्यकारेण प्रतिपादितं। तथैव नागेशभट्टः प्रतिपादयति। कथं तत्र यतो हि जातिपक्षेपि तज्जात्याश्रय तद्व्यक्तिविषयकत्वेव तत्र एतस्य विचारः भवति। एवं तत्र एकः शास्त्रदृष्टान्तः अपरः लौकिकः। एकः शास्त्रदृष्टान्तः अपरः लौकिकः तयोः आश्रयेण लक्ष्यानुराधो तत्र शास्त्रदृष्टान्तः जातिपक्षोऽपि वर्तते लौकिकः व्यक्तिपक्षः वर्तते। यस्य आश्रयणेन तत्र लक्ष्यसिद्धिः सः पक्षाश्रयणीयः। अतएव कथयति तत्रैकः शास्त्रदृष्टान्तः अपरः लौकिकः तयोः आश्रयेण लक्षानुसारो बीजम् इत्येव वक्तुम् उचितम्। अन्यथा तव व्यक्तिपदार्थाश्रयेण सम्मते सकृद्गति न्याये कुरुतात् त्वम् इत्युदाहरणम् असंगतं स्यात्। एतत्र सकृद् सिद्धिबाधितं तत् न सिद्ध्येत्। एवं कुरु शब्दार्हेर् लुकि वचनस्य तातंग भावे पक्षे चारितार्थेन कुरु शब्दात् हे तातंगी इति वचनस्य अनवकाशत्वेन विप्रतिषेधः प्रवृत्तेः इति एव रूपेण नागेशभट्टः प्रतिपादितवान्। इत्थं भूयान् विचारः अद्य एतस्मिन् विषये विहितः। अग्रेपि भूयान् विचारः वर्तते तस्मिन् विषये अग्रे चिन्तनं भविष्यति। अत्रैव अद्य विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।